चतुर्थोऽध्यायः। ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जजाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तान् तुष्टुवुः प्रणतिनम्र शिरोधरां सा वाग्भिः प्रहस्य पुलकोद्गमचारुदेहाः देव्या जजाततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वानतास्म परिपालय देवि विश्वम् किं वर्णजाम तव रूपमचिन्त्य मे तत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतामव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्यास्तमस्तसुरता समुदीरणेन तृप्तिं प्रजातु सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैस्त्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वामभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका स्विमलर्घ्यजुषान्निधानामुद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाया वार्ता च सर्वजगतां परमार्त्रिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासु दुर्गभवसागरनौरसङ्गा श्रीः कैटभारहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा एषत्सहासममलं परिपूर्णचन्द्राबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्राहितमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकरालाम् उद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाया सद्यो विनाशयति कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यन्तानि
दैत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रजाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थे स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रजान्तु मत्वेति नूनमहितान्मिनिहंसि देवी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रजान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमं सुमदिन्दुखण्डा योग्याननं तव विलोकयतान्तदेतात् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरीष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिकुत्रा चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यवास्तम् अस्माकमुन्मदरसुरारिभवन्नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन जाम्बिके घण्टास्वनेन नः पाहि चापज्यानेः स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे भ्राणेनात्मनशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषुरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच व्रियतान् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापीवरो देयस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्थिविभवैर्धनदारादिसम्पदाम् वृद्धगे स्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा इत्येतत् कथितं भूपसर्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवता वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी
तच्छृणुष्व मजाख्यातं यथावत् कथयामि ते। ह्रीं ॐ श्रीदुर्गार्पणमस्तु।